श्रीः श्रीमद्वाल्मीकि रामायणं सुंदरकाण्डः प्रथमः सर्गः सागरलंघनम् ततो रावणनीतायाः सीतायाः शत्रुकर्षणः इयेष पदमन्वेष्टुं चारणाचरिते पथि दुष्करम् निष्प्रतिद्वन्द्वं चिकीर्षन् कर्मवानरः समुदग्रशिरोग्रीवो गवां पतिरिवा बभौ अथ वैदूर्यवर्णेषु शाद्वलेषु महाबलः धीरः सलिलकल्पेषु विचचार यथा सुखम् द्विजान् वित्रासयन् भीमान् उरसा पादपान् हरन् मृगांश सुबहून्निघ्नन् प्रवृद्ध इव केसरी नीललोहितमाञ्जिष्टपत्रवर्णैः सितासितैः स्वभावविहितैश्चित्रैः धातुभिः समलम् कृतम् कामरूपिभिराविष्टमभीक्ष्णम् सपरिच्छदैः यक्षकिन्नरगन्धर्वैः देवकल्पैश्च पन्नगैः ततस्य गिरिवर्यस्य तले नागवरायुते तिष्ठन् कपिवरस्तत्र हृदे नाग इवा बभौ स सूर्याय महेन्द्राय पवनाय स्वयम्भुवे भूतेभ्यश्चाञ्जलिम् कृत्वा चकारगमने मतिम् अञ्जलिम् प्रामुखः कुर्वन् पवनायात्मयो नये ततो हि ववृधे गन्तुम् दक्षिणो दक्षिणाम् दिशम् प्लवङ्ग प्रवरैर्दृष्टः प्लवने कृतनिश्चयः ववृधे रामवृद्ध्यर्थम् समुद्र इव पर्वसु निष्प्रमाणशरीरः सन् लिलङ्घयुषुरर्णवम् बाहुभ्याम् पीडयामास चरणाभ्याम् च पर्वतम् स चचालाचलश्चापि मुहूर्तम् कपिपीडितः तरूणाम् पुष्पिताग्राणाम् सर्वम् पुष्पमशातयत् तेन पादपमुक्तेन पुष्पौघेण सुगन्धिना सर्वतः संवृतशैलो बभौ पुष्पमयो यथा तेन चोत्तमवीर्येण पीड्यमानः स पर्वतः सलिलम् सम्प्रसुस्राव मदम् मत्त इव द्विपः पीड्यमानस्तु बलिना महेन्द्रस्तेन पर्वतः रीतिर्निर्वर्तयामास काञ्चनाञ्जनराजतीः मुमोच च शिलाशैलो विशालाः सुमनःशिलाः मध्यमेनार्चिषा जुष्टो धूमराजीरिवानलः गिरिणा पीड्यमानेन पीड्यमानानि सर्वतः गुहाविष्टानि भूतानि विनेदुर्विकृतैस्वरैः स महासत्त्वसन्नादः शैलपीडानिमित्तजः पृथिवीम् पूरयामास दिशश्चोपवनानि च शिरोभिः पृथिभिः सर्पा व्यक्तस्वस्तिकलक्षणैः वमन्तः पावकम् घोरम् ददंशुर्दशनैः शिलाः तास्तदा सविषैर्दष्टाः कुपितैस्तैर्महाशिलाः जज्वलुः पावकोद्दीप्ता बिभिदुश्च सहस्रधा यानि चौषधजालानि तस्मिञ्जातानि पर्वते विषघ्नान्यपि नागानाम् नशेकुः शमितुम् विषम् भिद्यतेयम् गिरिर्भूतैः इति मत्वा तपस्विनः त्रस्ता विद्याधरास्तस्मात् उत्पेतु स्त्रीगणैः सह पानभूमिगतम् हित्वा हैममासवभाजनम् पात्राणि च महार्हाणि करकांश हिरण्मयान् लेह्यानुच्चावचान् भक्ष्यान् मांसानि विविधानि च आर्षभाणि च चर्माणि खड्गांश्च कनकत्सरून् कृतकण्ठगुणाः क्षीबा रक्तमाल्यानुलेपनाः रक्ताक्षाः पुष्कराक्षाश्च गगनम् प्रतिपेदिरे हारनूपुरकेयूर पारिहार्यधरा स्त्रियः विस्मिताः सस्मितास्तस्तुः आकाशे रमणैः सह दर्शयन्तो महाविद्याम् विद्याधरमहर्षयः सप्रियास्तस्तुराकाशे वीक्षाम् चक्रुश्च पर्वतम् शुश्रुवुश्च तदा शब्दम् ऋषीणाम् भावितात्मनाम्
चारणानां च सिद्धानां स्थितानां विमलेंबरे येष पर्वत संकाशो हनुमान मारुतात्मजः तितीर्षति महावेगः सागरं मकरालयं रामार्थं वानरार्थं च चिकीर्षन् कर्म दुष्करं समुद्रस्य परं पारं दुष्प्रापं प्राप्तुमिच्छति इति विद्याधरा श्रुत्वा वचस्तेषां तपस्विनां तम प्रमेयं ददृशुः पर्वते वानरर्षभम् दुदुवे च स रोमाणी चकंपे चाचलोपमः ननाद सुमहानादं समहानिवतो यदः आनुपूर्व्येण वृत्तं च लांगूलं रोमभिश्चितं उत्पतिश्चन् विचिक्षेप पक्षिराज इवो रगं तस्य लांगूलमाविद्धं आत्तवेगस्य पृष्ठतः ददृशे गरुडेनेव क्रियमाणो महोरगः बाहू संस्तंभयामास महापरिघसन्निभौ ससाद च कपिकट्ट्यां चरणौ शञ्चुकोचच संहृत्य च भुजौ श्रीमान् तथैव च शिरोधरां तेजः सत्त्वं तथा वीर्यम् आविवेश स वीर्यवान् मार्गमालोकयन् दूरात् ऊर्ध्वं प्रणिहिते क्षणः रुरोध हृदये प्राणान् आकाशमवलोकयन् पद्भ्यां दृढमवस्थानं कृत्वा स कपिकुञ्जरः निकुञ्च कर्णौ हनुमान् उत्पतिष्यन् महाबलौ वानरान् वानरश्रेष्ठ इदं वचनमब्रवीत् यथा राघव निर्मुक्तः शरश्वसन विक्रमः गच्छेत् तद्वद्गमिष्यामि लंकां रावण पालिताम् नहि द्रक्ष्यामि यदि ताम् लंकायां जनकात्मजाम् अनेनैव हि वेगेन गमिष्यामि सुरालयम् यदि वा त्रिदिवे सीताम् न द्रक्ष्यामि कृतश्रमः बद्ध्वा राक्षसराजानम् आनयिष्यामि रावणम् सर्वथा कृतकार्योऽहम् येष्यामि सह सीतया आनयिष्यामि वा लंकां समुत्पाट्य स रावणाम् एवमुक्त्वा तु हनुमान् वानरान् वानरोत्तमः उत्पपाताथ वेगेन वेगवान्न विचारयन् सुपर्णमिव चात्मानं मेने स कपिकुञ्जरः समुत्पतति तस्मिंस्तु वेगात्ते नगरोहिणः संहृत्य विटपान् सर्वान् समुत्पेतुः समन्ततः स मत्तको यष्टिभकान् पादपान् पुष्पशालिनः उद्वहन्नूरुवेगेन जगाम विमलेऽम्बरे ऊरुवेगोद्धता वृक्षा मुहूर्तं कपिमन्वयुः प्रस्थितं दीर्घमध्वानं स्वबन्धुमिव बान्धवाः तदूरुवेगोन्मथिताः सालाश्चान्ये न गोत्तमाः अनुजग्मुर्हनूमन्तं सैन्यायिव महीपतिं सपुष्पिताग्रैर्बहुभिः पादपैरन्वितकपिः हनुमान् पर्वताकारो बभूवाद्भुतदर्शनः सारवन्तोऽथ ये वृक्षा न्यमञ्जल्लवणाम्भसी भयादिव महेन्द्रस्य पर्वतावरुणालये स नानाकुसुमैकीर्णः कपिः साङ्कुरकोरकैः शुशुभे मेघसङ्काशः खद्योतैरिव पर्वतः विमुक्तास्तस्य वेगेन मुक्त्वा पुष्पाणि ते द्रुमाः अवशीर्यन्त सलिले निवृत्ताः सुहृदो यथा लघुत्वेनोपपन्नं तत् विचित्रं सागरे पतत् द्रुमाणां विविधं पुष्पं कपिवायुसमीरितं पुष्पोघेनानुविद्धेन नानावर्णेन वानरः भवो मेघ इवोद्यन्वै विद्युद्गणविभूषितः तस्य वेगसमाधूतैः पुष्पैस्तोयमदृश्यत ताराभिरभिरामाभिः उदिताभिरिवाम्बरम् तस्याम्बरगतो बाहू ददृशाते प्रसारितौ पर्वताग्राद् विनिष्क्रान्तौ पञ्चास्याविवपन्नगौ पिबन्निव बभौ श्रीमान् सोर्मिमालं महार्णवम्
पिपासुरिव चाकाशं ददृशे स महाकपिः तस्य विद्युत्प्रभाकारे वायुमार्गानुसारिणः नयने संप्रकाशेते पर्वतस्था विवानलौ पिंगे पिंगाक्षमुख्यस्य बृहती परिमण्डले चक्षुषी संप्रकाशेते चंद्रसूर्या विबोधितौ मुखं नासिकया तस्य ताम्रया ताम्रमा बभौ संध्यया समभिस्पृष्टं यथा सूर्यस्य मण्डलं लांगूलं च समाविद्धं लवमानस्य शोभते अम्बरे वायुपुत्रस्य शक्रध्वज इवोच्छ्रितः लांगूलचक्रेण महाने शुक्लदंष्ट्रो नीलात्मजः विरोचत महाप्राज्ञः परिवेशीव भास्करः तिद्देशेनाभिप्ताम्रेण रराजसमहाकपिः महता धारितेनेव गिरिर्गैरिकधातुना तस्य वानरसिंहस्य प्लवमानस्य सागरं कक्षान्तरगतो वायुः जीमूत इव गर्जति खेयता निपतन्त्युल्का ह्युत्तरान्ताद्विनिसृता दृश्यते सानुबन्धा च तथा स कपिकुञ्जरः पतत्पतङ्गसंकाशो व्यायतः शुशुभे कपिः प्रवृद्ध इव मातङ्गः कक्षया बध्यमानया उपरिष्टाच्छरीरेण छायया चावगाढया सागरे मारुताविष्टा नव्रिवासीत्तदा कपिः यं यं देशं समुद्रस्य जगामस महाकपिः सस तस्योरुवेगेन सोन्माद इव लक्ष्यते सागरास्योर्मिमालानां उरसा शैलवर्ष्मणा अभिघ्नंस्तु महावेगः पुप्लुवे स महाकपिः कपिवातश्च बलवान् मेघवातश्च निःसृतः सागरं भीमनिर्घोषं कम्पयामास तुर्भृशं विकर्षन्नूर्मिजालानि बृहन्ति नवणाम्भसः पुप्लुवे कपिशार्दूलो विकिरन्निव रोदसी मेरुमन्दरसङ्काशान् उद्गतान् स महार्णवे अत्यक्रामन्महावेगः तरङ्गान् गणयन्निव तस्य वेगसमुद्धूतं जलं सजलदं तदा अम्बरस्तं बिबभ्राज शारदाभ्रमिवाततं तिमिनक्र झषाक्कूर्मा दृश्यन्ते विवृतास्तदा वस्त्रापकर्षणेनेव शरीराणि शरीरिणां प्लवमानं समीक्ष्याथ भुजङ्गाः सागरालयाः व्योम्नितं कपिशार्दूलं सुपर्ण इति मे निरे दशयोजन विस्तीर्णा त्रिंशद्योजनमायता छाया वानरसिंहस्य जले चारुतराभवत् श्वेताभ्रघनराजीव वायुपुत्रानुगामिनी तस्य सा शुशुभे छाया पितता लवणाम्भसी शुशुभे स महातेजा महाकायो महाकपिः वायुमार्गे निरालम्बे पक्षवानिव पर्वतः येनासौ याति बलवान् वेगेन कपिकुञ्जरः तेन मार्गेण सहसा द्रोणीकृत इवार्णवः आपाते पक्षिसङ्घानाम् पक्षिराज इवा बभौ हनुमान् मेघजालानि प्रकर्षन् मारुतो यथा प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव लक्ष्यते पाण्डरारुणवर्णानि नीलमाञ्जिष्ठकानि च कपिना कृष्यमाणानि महाभ्राणि च काशिरे प्लवमानन्तु तं दृष्ट्वा प्लवगं त्वरितं तदा ववृषुः पुष्पवर्षाणि देवगन्धर्वचारणाः तताप नहितं सूर्यः प्लवन्तं वानरेश्वरं शिशेवे च तदा वायु रामकार्यार्थसिद्धये ऋषयस्तुष्टुवश्चैनं प्लवमानं विहायसा जगुश्च देवगन्धर्वाः प्रशंसन्तो महोजसं नागाश्च तुष्टूर्यक्षा रक्षांसि विबुधा खगाः
प्रेक्ष्याकाशे कपिवरं सहसा विहतक्लमं तस्मिन् प्लवगशार्दूले प्लवमाने हनुमती इक्ष्वाकुकुलमानार्थी चिन्तयामास सागरः साहाय्यं वानरेन्द्रस्य यदिनाहं हनुमतः करिष्यामि भविष्यामि सर्ववाच्यो विवक्षताम् अहमिक्ष्वाकुनाथेन सगरेण विवर्धितः इक्ष्वाकु सचिवश्चायं नावसीदितुमर्हति तथा मया विधातव्यं विश्रमेत यथा कपिः शेषं च मयि विश्रान्तः सुखेनातिपतिष्यति इति कृत्वा मतिं साध्वीं समुद्रच्छन्नमम्भसि हिरण्यनाभं मैनाकमुवाच गिरिसत्तमं त्वमिहासुरसङ्घानां पातालतलवासिनां देवराज्ञा गिरिश्रेष्ठ परिघस्सन्निवेशितः त्वमेषां जातवीर्याणां पुनरेवोत्पतिष्यतां पातालस्याप्रमेयस्य द्वारमावृत्य तिष्ठति तिर्यगूर्ध्वमधश्चैव शक्तिस्ते शैलवर्धितुं तस्मात् सञ्चोदयामि त्वाम् उत्तिष्ठ नगसत्तम स एष कपिशार्दूलस्त्वामुपैष्यति वीर्यवान् हनुमान् रामकार्यार्थं भीमकर्मा खमाप्लुतः अस्य साह्यं मया कार्यम् इक्ष्वाकुहितवर्तिनः मम ईक्ष्वाकवः पूज्याः परं पूज्यतमास्तव कुरु साचिव्यमस्माकं न न कार्यमतिक्रमेत् कर्तव्यमकृतं कार्यं सतां मन्युमुदीरयेत् सलिलादूर्ध्वमुत्तिष्ठ तिष्ठत्वेष कपिस्त्वयि अस्माकमतिथिश्चैव पूज्यश्च प्लवतां वरः चामीकरमहानाभ देवगन्धर्वसेविता हनूमांस्त्वयि विश्रान्तः ततशेषं गमिष्यति काकुत्स्थस्यानृशंस्यं च मैथिल्याश्च विवासनं श्रमं च प्लवगेन्द्रस्य समीक्ष्योत्थातुमर्हसि हिरण्यनाभो मैनाको निशम्य लवणाम्भसः उत्पपातजलात्पूर्णं महाद्रुमलतायुतः स सागरजलं भित्त्वा बभूवाभ्युत्थितस्तदा यथा जलधरं भित्त्वा दीप्तरश्मिरदिवाकरः स महात्मा मुहूर्तेन पर्वतस्सलिलावृतः दर्शयामास शृङ्गाणि सागरेण नियोजितः शातकुम्भमयैः शृङ्गैः सकिन्नरमहोरगैः आदित्योदयसङ्काशैः आलिकद्भिरिवाम्बरम् सप्तजाम्बूनदैः शृङ्गैः पर्वतस्य समुत्थितैः आकाशं शस्त्रशङ्काशम् अभवत् काञ्चनप्रभम् जातरूपमयैः शृङ्गैः भ्राजमानैः स्वयं प्रभैः आदित्यशतशङ्काशः सोऽभवत् गिरिसत्तमः तमुत्थितमसङ्गेन हनुमानग्रतस्थितं मध्ये लवणतो यस्य विघ्नोऽयमिति निश्चितः स तमुच्छ्रितमत्यर्थं महावेगो महाकपिः उरसा पातयामास जीमूतमिव मारुतः स तथा पातितस्तेन कपिना पर्वतोत्तमः बुद्ध्वा तस्य कपेर्वेगं जहर्ष च ननाद च तमाकाशगतं वीरं आकाशे समुपस्थितः प्रीतो हृष्टमनावाक्यम् अब्रवीत् पर्वतकपिं मानुषं धारयन् रूपम् आत्मनः शिखरे स्थितः दुष्करं कृतवान् कर्म त्वमिदं वानरोत्तम निपत्य मम शृङ्गेषु विश्रमस्व यथा सुखं राघवस्य कुले जातैः उदधिस्परिवर्धितः सत्त्वाम रामहिते युक्तं प्रत्यर्चयति सागरः कृते च प्रतिकर्तव्यं येष धर्मः सनातनः सोऽयं तत्प्रतिकारार्थी त्वत्तः सम्मानमर्हति त्वन्निमित्तमनेनाहं बहुमानात् प्रचोदितः योजनानां शतं चापि कपिरेष खमाप्लुतः तव सानुषु विश्रान्तः शेषं प्रक्रमतामिति
तिष्ठत्वं हरिशार्दूल मयि विश्रम्य गम्यताम् तदिदं गंधवत्स्वादु कंदमूल फलं बहु तदा स्वाद्य हरिश्रेष्ठ विश्रम्यश्वो गमिष्यसि अस्माकमपि संबंधः कपि मुख्य त्वयास्ति वै प्रख्यातस्त्रिषु लोकेषु महागुण परिग्रहः वेगवन्तप्लवन्तो ये प्लवगा मारुतात्मजा तेषां मुख्यतमं मन्ये त्वामहं कपिकुञ्जरा अतिथिः किल पूजार्हः प्राकृतोऽपि विजानता धर्मं जिज्ञासमानेन किं पुनर्यादृशो भवान् त्वं हि देववरिष्ठस्य मारुतस्य महात्मनः पुत्रस्तस्यैव वेगेन सदृशकपिकुञ्जरा पूजिते त्वयि धर्मज्ञ पूजां प्राप्नोति मारुतः तस्मात् त्वं पूजनीयो मे शृणु चाप्यत्र कारणं पूर्वं कृतयोगे तात पर्वतापक्षिणो भवन् तेभि जग्मुर्दिशः सर्वा गरुडानिल वेगिनः ततस्तेषु प्रयातेषु देवसङ्घाः सहर्षिभिः भूतानि च भयं जग्मुः तेषां पतनशङ्कया ततक्रुद्धः सहस्राक्षः पर्वतानां शतक्रतुः पक्षांश्चिच्छेदवज्रेण तत्र तत्र सहस्रशः स मामुपगतः क्रुद्धो वज्रमुद्यम्य देवराट् ततोऽहं सहसा क्षिप्तः श्वसनेन महात्मना अस्मिन् लवणतो ये च प्रक्षिप्तप्लवगोत्तमा गुप्तपक्षसमग्रश्च तव पित्राभिरक्षितः ततोऽहं मानयामि त्वां मान्यो हि मम मारुतः त्वया मे ह्येष सम्बन्धः कपि मुख्यमहागुणः अस्मिन्नेवं गते कार्ये सागरस्य ममैव च प्रीतिं प्रीतमना कर्तुं त्वमर्हसि महाकपे श्रमं मोक्षय पूजां च गृहाण कपि सत्तमा प्रीतिं च बहुमन्यस्व प्रीतोऽस्मि तव दर्शनात् एव मुक्तः कपि श्रेष्ठः तं नगोत्तममब्रवीत् प्रीतोऽस्मि कृतमातिथ्यं मन्निरेषोपनीयताम् त्वरते कार्यकालो मे ह्यहश्च व्यतिवर्तते प्रतिज्ञा च मया दत्ता न स्थातव्यमिहान्तरा इत्युक्त्वा पाणिना शैलम् आलभ्य हरिपुङ्गवः जगामाकाशमाविश्य वीर्यवान् प्रहसन्निव स पर्वतसमुद्राभ्यां बहुमानादवेक्षितः पूजितश्चोपपन्नाभिः आशीर्भिरनिलात्मजः अथोर्ध्वं दूरमुत्पत्त्य हित्वा शैलमहार्णवौ पितुः पन्था नमास्थाय जगाम विमलेऽम्बरे ततश्चोर्ध्वगतिं प्राप्य गिरिं तमवलोकयन् वायुसूनिर्निरालम्बे जगाम विमलेऽम्बरे तद्वितीयं हनुमतो दृष्ट्वा कर्म सुदुष्करं प्रशशंसुः सुराः सर्वे सिद्धाश्च परमर्षयः देवताश्चाभवन् हृष्टाः तत्रस्थास्तस्य कर्मणा काञ्चनस्य सुनाभस्य सहस्राक्षश्च वासवः उवाच वचनं श्रीमान् परितोषात् सगद्गतम् सुनाभं पर्वतश्रेष्ठं स्वयमेव शचीपतिः हिरण्यनाभशैलेन्द्र परितुष्टोऽस्मि ते भृशम् अभयं ते प्रयच्छामि तिष्ठसौम्य यथा सुखं साह्यं कृतं त्वया सौम्य विक्रान्तस्य हनूमतः क्रमतो योजनशतं निर्भयस्य भये सति रामस्यैष हितायैव यातिदाशरथेर्हरिः सत्क्रियां कुर्वता तस्य तोषितोऽस्मि भृशं त्वया ततत्प्रहर्षमगमत् विपुलं पर्वतोत्तमः देवतानां पतिं दृष्ट्वा परितुष्टं शतक्रतुं स वै दत्तवरक्षैलो बभूवावस्थितस्तदा हनुमांश्च मुहूर्तेन व्यतिचक्रामसागरं ततो देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः अब्रुवन् सूर्यसङ्काशां सुरसां नागमातरम् अयं वातात्मजः श्रीमान् प्लवते सागरोपरि
हनुमान्नामतस्य त्वं मुहूर्तं विघ्नमाचर राक्षसं रूपमास्थाय सुघोरं पर्वतोपमं दंष्ट्राकरालं पिंगाक्षं वक्त्रं कृत्वा नभस्पृशं बलमिच्छामहे ज्ञातुं भूयश्चास्य पराक्रमं त्वां विजेष्यत्युपायेन विषादं वागमिष्यति एवमुक्त्वा तु सा देवी दैवतैरभिसत्कृता समुद्रमध्ये सुरसा बिभ्रती राक्षसं वपुः विकृतं च विरूपं च सर्वस्य च भयावहं प्लवमानं हनुमन्तं आवृत्येदमुवाचः मम भक्षप्रदिष्टस्त्वं ईश्वरैर्वानरर्षभा अहं त्वां भक्षयिष्यामि प्रविशेदं ममाननम् एवमुक्तः सुरसया प्राञ्जलिर्वानरर्षभः प्रहृष्टवदन श्रीमान् सुरसां वाक्यमब्रवीत् रामो दाशरथि श्रीमान् प्रविष्टो दण्डकावनम् लक्ष्मणेन सह भ्रात्रा वैदेह्या चापि भार्यया अन्यकार्यविषक्तस्य बद्धवैरस्य राक्षसैः तस्य सीता हृता भार्या रावणेन यशस्विनी तस्याः सकाशं दूतोऽहं गमिष्ये रामशासनात् कर्तुमर्हसि रामस्य साह्यं विषयवासिनी अथवा मैथिलीं दृष्ट्वा रामं चाक्लिष्टकारिणम् आगमिष्यामि ते वक्त्रं सत्यं प्रति शृणोमि ते एवमुक्ता हनुमता सुरसा कामरूपिणी अब्रवीन्नातिवर्तेन्मां कश्चिदेशवरो मम तं प्रयान्तं समुद्वीक्ष्य सुरसा वाक्यमब्रवीत् बलं जिज्ञासमाना वै नागमाता हनुमतः प्रविश्य वदनं मेद्य गन्तव्यं वानरोत्तमा वर एष पुरा दत्तो मम धात्रेति सत्वरा व्यादाय वक्त्रं विपुलं स्थिता सा मारुतेः पुरः एवमुक्तः सुरसया क्रुद्धो वानरपुङ्गवः अब्रवीत् कुरु वै वक्त्रं येन मां विषहिष्यसे इत्युक्त्वा सुरसां क्रुद्धो दशयोजनमायतां दशयोजनविस्तारो बभूव हनुमांस्तदा तं दृष्ट्वा मेघसंकाशं दशयोजनमायतं चकार सुरसाप्यास्यं विंशद्योजनमायतं तद्दृष्ट्वा व्यादितं चास्यं वायुपुत्रसुबुद्धिमान् दीर्घजिह्वं सुरसया सुघोरं नरकोपमं स संक्षिप्यात्मनः कायं जीमूत इव मारुतिः तस्मिन् मुहूर्ते हनुमान् बभूवाङ्गुष्टमात्रकः सोऽभिपत्याशु तद्वक्त्रं निष्पत्य च महाजवः अन्तरिक्षे स्थितः श्रीमान् इदं वचनमब्रवीत् प्रविष्टोऽस्मि हि ते वक्त्रं दाक्षायणि नमोऽस्तु ते गमिष्ये यत्र वैदेहि सत्यश्चासीद्वरस्तव तं दृष्ट्वा वदनान्मुक्तं चन्द्रं राहुमुखादिव अब्रवीत् सुरसा देवी स्वेन रूपेण वानरम् अर्थसिद्ध्यै हरिश्रेष्ठ गच्छ सौम्य यथा सुखं समानयस्व वैदेहीं राघवेण महात्मना तत्तृतीयं हनुमतो दृष्ट्वा कर्म सुदुष्करं साधु साध्विति भूतानि प्रशशं सुस्तदा हरिम् जगामाकाशमाविश्य वेगेन गरुडोपमः सेविते वारिधाराभिः पतगैश्च निषेविते चरिते कैशिकाचार्यैः ऐरावत निषेविते सिंहकुञ्जरशार्दूल पतगोरगवाहनैः विमानैः सम्पतद्भिश्च विमलैः समलं कृते वज्राश निसमाघातैः पावकैरुपशोभिते कृतपुण्यैर्महाभागैः स्वर्गजिद्भिरलं कृते वहता हव्यमत्यर्थं सेविते चित्रभानुना ग्रहनक्षत्रचन्द्रार्क तारागणविभूषिते महर्षिगणगन्धर्व नागयक्षसमाकुले विविक्ते विमले विश्वे विश्वावसुनिषेविते देवराजगजाक्रान्ते चन्द्रसूर्यपथे शिवे विताने जीवलोकस्य वितते ब्रह्मनिर्मिते
बहुश सेविते वीरैः विद्याधरगणैर्वरैः जगाम वायुमार्गे च गरुत्मानिव मारुतिः हनुमान् मेघजालानि प्रकर्षन् मारुतो यथा काला गरुसवर्णानि रक्तपीतसितानि च कपिना कृष्यमाणानि महाभ्राणि च काशिरे प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रावृषीन् दुरिवा भाति निष्पतन् प्रविशंस्तदा प्रदृश्यमानः सर्वत्र हनुमान् मारुतात्मजः भेजेऽम्बरम् निरालम्बम् लम्बपक्ष इवाद्रिराट् प्लवमानम् तु तम् दृष्ट्वा सिंहिका नाम राक्षसी मनसा चिन्तयामास प्रवृद्धा कामरूपिणी अद्य दीर्घस्य कालस्य भविष्याम्यहमाशिता इदं हि मे महत्सत्त्वं चिरस्य वशमागतम् इति सञ्चिन्त्य मनसा छायामस्य समाक्षिपत् छायायां गृह्यमाणायां चिन्तयामास वानरः समाक्षिप्तोऽस्मि सहसा पङ्गूकृतपराक्रमः प्रतिलोमे नवातेन महानौरिव सागरे तिर्यगोर्ध्वमधश्चैव वीक्षमाणस्ततः कपिः ददर्श स महत्सत्त्वम् उत्थितम् लवणाम्भसः तद्दृष्ट्वा चिन्तयामास मारुतिर्विकृताननम् कपिराजेन कथितम् सत्त्वमद्भुतदर्शनम् छायाग्राहि महावीर्यम् तदिदम् नात्र संशयः सताम् बुद्ध्वार्थतत्त्वेन सिंहिकाम् मतिमान् कपिः व्यवर्धत महाकायः प्रावृषीव बलाहकः तस्य सा कायमुद्वीक्ष्य वर्धमानम् महाकपेः वक्त्रम् प्रसारयामास पातालान्तरसन्निभम् घनराजीव गर्जन्ती वानरम् समभिद्रवत् स ददर्श ततस्तस्या विवृतम् सुमहन्मुखम् कायमात्रम् च मेधावी मर्माणि च महाकपिः स तस्या विवृते वक्त्रे वज्रसंहननः कपिः संक्षिप्य मुहुरात्मानम् निपपात महाबलः आस्येतस्या निबज्जन्तम् ददृशुः सिद्धचारणाः ग्रस्यमानम् यथा चन्द्रम् पूर्णम् पर्वणि राहुणा ततस्तस्या नखैस्तीक्ष्णैः मर्माण्युत्कृत्य वानरः उत्पपाताथ वेगेन मनः सम्पात विक्रमः ताम् तु दृष्ट्या च धृत्या च दाक्षिण्येन निपात्यैः स कपिप्रवरो वेगात् ववृधे पुनरात्मवान् कृतहृत्सा हनुमता पपात विधुराम्भसि स्वयम्भुवेव हनुमान् सृष्टस्तस्याविनाशने ताम् हताम् वानरेणाशु पतिताम् वीक्ष्य सिंहिकाम् भूतान्याकाशचारिणि तमूचु प्लवगोत्तमम् भीममद्य कृतम् कर्म महत्सत्त्वम् त्वया हतम् साधयार्तमभिप्रेतम् अरिष्टम् प्लवताम् वरा यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव स्मृतिर्धृतिर्मतिर्दाक्ष्यम् सकर्मसु न सीदति सतैः सम्भावितपूज्यैः प्रतिपन्नप्रयोजनः जगामाकाशमाविश्य पन्नगाशनवत्कपिः प्राप्तभूयिष्ठपारस्तु सर्वतः प्रतिलोकयन् योजनानाम् शतस्यान्ते वनराजिम् ददर्श सः ददर्श च पतन्नेव विविधद्रुमभूषितम् द्वीपम् शाखामृगश्रेष्ठो मलयोपवनानि च सागरम् सागरानूपम् सागरानूपजान् द्रुमान् सागरस्य च पत्नीनाम् मुखान्यपि विलोकयन् स महामेघसङ्काशम् समीक्ष्यात्मानमात्मवान्
निरुन्धन्तमिवाकाशम् चकारमतिमान्मतिम् कायवृद्धिम् प्रवेगम् च मम दृष्ट्वैव राक्षसाः मयि कौतूहलम् कुर्युः इति मे ने महाकपिः ततः शरीरम् संक्षिप्य तन्महीधरसन्निभम् पुनः प्रकृतिमापेदे वीतमोह इवात्मवान् तद्रूपमतिसंक्षिप्य हनूमान् प्रकृतौ स्थितः त्रीन् क्रमानिव विक्रम्य बलिवीर्यहरो हरिः सचारु नानाविधरूपधारी परम् समासाद्य समुद्रतीरम् परैरशक्यम् प्रतिपन्नरूपः समीक्षितात्मा समवेक्षितार्थः ततः सलम्बस्य गिरे समृद्धे विचित्रकूटे निपपातकूटे सकेतकोद्दालक नारिकेले महाद्रिकूट प्रतिमो महात्मा ततस्तु सम्प्राप्य समुद्रतीरम् समीक्ष्य लंकाम् गिरिराजमूर्ध्नि कपिस्तु तस्मिन् निपपात पर्वते विधूय रूपम् व्यथयन् मृगद्विजाने ससागरम् दानवपन्नगायुतम् बलेन विक्रम्य महोर्मिमालिनम् निपत्य तीरे च महोदधेस्तदा ददर्श लङ्कामरावतीमिव इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायाम् संहितायाम् सुन्दरकाण्डे सागरलङ्घनम् नाम प्रथमः सर्गः।